सर्वेभ्यः नमस्कारः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य साक्षात्कारधारायां सुरभारती सम्पासकानां भवतां हार्दं स्वागतम्। मित्राणि, ये तापं शमयन्ति सङ्गतिभृतां ये दानशृङ्गारिणो येषां वृत्तिरतीव निर्मलतरा येषां न भग्नं व्रतं ये सर्वानपि तोषयन्ति सततं ते साधवो दुर्लभा गंगावत् गजगण्डवत् गगनवत् गाङ्गेयवत् गेयवत्। एतस्य सुभाषितस्य प्रत्यक्षं निदर्शनं केन्द्रीयसंस्कृतविश्वविद्यालयस्य सम्मान्यः कुलपतिः आचार्य श्रीनिवासवरखेडी महोदयः अस्ति। सः अद्य अस्माभिः सह साक्षात्कारधारायाम् उपस्थितः अस्ति। अद्य स्वामी विवेकानंद जयन्ती अवसरे पुण्यप्रसंगे तेषां कुलपतित्वेन कार्यकालस्यापि वर्षद्वयं पूर्णतां याति इति सर्वेपि वयं प्रसन्नाः। महोदयस्य साक्षात्कारे स्वागतं कुर्मः। सर्वेभ्यः प्रणामः। महोदय, केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतित्वेन अद्य भवतः वर्षद्वयं पूर्णं। कथम् अनुभवति भवान्? भवते वयम् अभिनन्दनानि वदामः। धन्यवादः। केन्द्रीयसंस्कृतविश्वविद्यालयस्य पौनपुत्यं प्राप्य अद्य वर्षद्वयं पूर्णं सञ्जातम्। एतस्मिन् प्रसङ्गे मया कश्चन तृप्तिविशेषः अनुभूयते। विश्वविद्यालयस्य दायित्वं स्वीकृत्य अत्र कालं व्यापयतः मे विश्वविद्यालयस्य बहूनां नूतनसहोद्योगिनाम् अस्माकं विश्वविद्यालयस्य ज्येष्ठानां वरिष्ठानां च आचार्याणां सहयोगेन नैकाः उपलब्धयः, नैके विशेषाः प्राप्ताः। तेन पौनपुत्रस्य अनुभवः मम बहु सुलभः आनन्ददायकश्च इति मम अनुभवः। सम्पूर्णजगति कस्मिन्नपि संस्कृतविश्वविद्यालये एतावती छात्रसङ्ख्या नास्ति। अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालये प्रायः 10,000 छात्राः पठन्तः सन्ति। ते सर्वेपि छात्राः भवन्तम् आदर्शरूपेण मन्यन्ते, श्रद्धया विश्वासेन भवतः जीवनं पश्यन्ति। तेषां छात्राणां कृते भवतः छात्रजीवनस्य कश्चित् प्रसङ्गः यद् भवान् अस्माभिः सह वक्तुं शक्नुयात्? मम छात्रजीवने अहं गुरुकुले आसम्। गुरुकुलवासिना मया बहवः प्रसङ्गाः स्मर्यन्ते। एकं निर्दिष्टं प्रसङ्गं न कथयामि, परन्तु अस्माकं गुरवः एकेपि पाठयन्ति स्म। ते केवलं निष्कारणं शास्त्रप्रवचनार्थमेव तेषां जीवनमासीत्। महती प्रेरणा प्राप्ता। विशिष्य अहं स्मरामि, अस्माकं परमगुरवः ते विश्रान्ताः आसन्, चरमे वयसि आसन्। कस्मिंश्चित् रात्रौ मया तत्र गतं। सापि एकादशी तिथिरासीत्। उपवासेन ते सन्तप्ताः आसन्। रात्रौ 10:00 अन्तिमक्षणे मया पृष्टम्, इदानीं शय्यां गच्छन्ति, श्वः आगमिष्यामि, कश्चन प्रश्नः वक्तव्यः विद्यते, जिज्ञासा अस्ति इत्युक्तौ। तैः झटिति स्वशय्यातः बहिर्निर्गत्य निर्वापितं दीपं पुनः प्रज्वाल्य स प्रश्नः अधुनैव करणीयः इत्युक्तौ। अहो, तदानीमेव तैः तद्विषये प्रश्नं समग्रं श्रुत्वा अहं श्वः एतस्य समाधानं करिष्यामि इत्यवोचम्। एवं तादृशाः शास्त्रार्थमेव जीवनं, शास्त्रविचार एव जीवनम् इति जीवन्तः महान्तः मया दृष्टाः। सा एव प्रेरणा अस्माकं छात्रजीवने सर्वत्र प्राप्ता। प्रत्येकमपि अस्माकम् अध्यापकः स्वपाठकाले केवलं न, अपि तु
प्रातः 5 वा रात्रौ 10 वा अस्मान् पाठयन्ति स्म। तदर्थं महान्तं समयं यच्छन्ति स्म, तदर्थं प्रयोजनं किमपि तेषां न पश्यन्ति स्म। एतादृशः अनुभवः मम छात्रजीवनस्य। महोदय, अद्यत्वेपि वयं पश्यामः, एषा भावना यथा भवतां गुरूणाम् आसीत्, अद्यैव समाधानम् अस्तु। प्रशासनिकक्षेत्रे अपि भवतः तथैव विचारः भवति, अद्यैव समाधानम् अस्तु इति। किम् अत्र गुरुपरम्परायाः एव प्रभावः वा? एवम् अस्माकं गुरवः, विशिष्य मम जीवने यम् अहम् आदर्शपुरुषं पश्यामि, ते निरन्तरं परिव्राजकाः आसन्, परिव्रजन्ति स्म निरन्तरं। ते भवन्ति उडुपीक्षेत्रस्य पेजावरमठस्य विश्वेशतीर्थश्रीपादाः। येषां नाम अधुना रामजन्मभूमिन्यासे अपि अस्ति। ते रामजन्मभूमिविमोचनार्थम् आजीवनं कार्यं तपः अकुर्वन् इति तेषां विषये महती श्रद्धा आभारतं वरीवर्ति। तेषां जीवनपद्धतिः एषा एव आसीत्। पाठे वा भवतु अथवा प्रशासने वा भवतु, समानरीत्या एतत् भगवत् कर्म, भगवत् सेवारूपं कर्म अद्यैव करणीयम्, अद्य करणीयम्, अद्यैव करणीयम्। अद्यापि मम भाति गृहीत इव केशेषु वृत्तिना धर्मम् आचरेत्। एतत् पौरपत्यम् इति वैभवस्य विषयो नास्ति, एतत् दायित्वम्, एतत् कर्तव्यम्। एतत् अवसरत्वेन मे प्राप्तं। 5 वर्षाणि भवन्ति। यत्किमपि कर्तुं मनसि इच्छा वा सङ्कल्पो वा 5 वर्षेषु एव करणीयम्। एषः कालः अमृतमयः कालः इति अहं चिन्तयामि। जीवनस्य पूर्वेषाम् आचार्याणां पूर्वजानां च पुण्यविशेषेण एतादृशः अवसरः प्राप्यते, सेवावसरः। अतः श्वः तत् कदा भविष्यति इति वयं न जानीमः। अद्य तु अस्माकं वर्तते, अद्य कार्यं करणीयम् इति मनसि सर्वदा भवति। महोदय, अत्र केन्द्रीयसंस्कृतविश्वविद्यालयं भवान् कुलपतिरूपेण आगतवान्। ततः प्राक् विविधसंस्थासु विविधपदेषु भवतः कार्यानुभवः अस्ति। अन्याः संस्थाः, एषः केन्द्रीयसंस्कृतविश्वविद्यालयः, अत्र किं वैलक्षण्यम् अनुभवति भवान्? महद्वैलक्षण्यं तु अस्ति इति सर्वे साक्षादेव पश्यन्ति। यथा अन्यविश्वविद्यालयाः संस्थाश्च यत्र मया कार्यं कृतं, ताश्च संस्थाः कायेन संख्यया च अल्पीयस्याः संस्था। अल्पत्वमपि एकं कारणम्, एतत् महत्त्वम्। एषा संस्था बृहती संस्था, पुनश्च एषा संस्था केन्द्रसर्वकारस्य प्रातिनिध्यमपि वहति। एतस्याः संस्थायाः शाखाः आभारतं प्रसृताः। कदाचित् मे एवं भाति, यथा महान् आम्रवृक्षः, अश्वत्थवृक्षो वा, आत्मनः कति शाखाः, कस्यां शाखायां कीदृशं फलं, कीदृशं पत्रम् इति स्वयमेव न जानाति इति महान् आम्रवृक्ष इव, अश्वत्थवृक्ष इव विशालोऽयं केन्द्रीयसंस्कृतविश्वविद्यालयः। अत्र महत्त्वमपि अस्ति, बृहत्वमपि अस्ति। नानाशाखाभेदेन संस्कृतयः अपि, नानासंस्कृतयः, नानाभाषाः, नानाप्रदेशाः अत्र संयुक्ताः। अखण्डं भारतमेव केन्द्रीयसंस्कृतविश्वविद्यालयः इति अहं मन्ये। भवतः नेतृत्वे अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयः न केवलं भारते अपि तु वैश्विकस्तरे स्वकीयां ख्यातिं वर्धयन् अस्ति। वयं पश्यामः, इदानीं मुक्तस्वाध्यायपीठस्य यदा विज्ञापनं जातं, प्रायः 26 देशेषु छात्राः पठितुं पञ्जीयनं कारितवन्तः। नैकद्वारा एतस्य विश्वविद्यालयस्य कृते A++ इति श्रेणी प्राप्ता, यच्च अन्येषां बहु समृद्धियुतानां विश्वविद्यालयानां कृते अपि स्वप्नमेव भवति। तद् भवतः नेतृत्वे सहजतया एतेन विश्वविद्यालयेन साधितम्। एतस्याः विकासयात्रायाः किं वैशिष्ट्यम् अस्ति इति अस्माकं कृते किञ्चित् वदतु कृपया। अहम् एवं चिन्तयामि, अस्य विश्वविद्यालयस्य पूर्वं रूपं राष्ट्रीयसंस्कृतसंस्था। पूर्वकुलपतयः अपि यथा आचार्यकुटुम्बशास्त्रिणः, तदनन्तरं राधावल्लभत्रिपाठिमहाभागाः, एतेपि विश्वविद्यालयस्य नानामुखेन विकासं कारितवन्तः। तेषामेव काले विश्वविद्यालयस्य तु प्रायशः वैश्विकस्तरः प्राप्त एव।
यथा वयं पश्यामः अनेन राष्ट्रीयसंस्कृतसंस्थानेनैव प्रस्तावः कृतः, अन्ताराष्ट्रीयसंस्कृतसङ्घोऽपि स्थापितः तस्मिन्नेव काले समकालमेव। अनन्तरं वैश्विक अन्ताराष्ट्रीयसंस्कृतसङ्घस्य नैके कार्यक्रमाः संस्थानस्य सहयोगेन सञ्जाताः। संस्थानस्य प्रकाशनानि विश्वप्रसिद्धानि, अत्र विश्वप्रसिद्धाः विद्वांसः कार्यमकुर्वन्। अहं स्मरामि DC त्रिपाठी महाभागः, अन्ताराष्ट्रीयख्यातिमन्तः विद्वांसः, एवं नैके महानुभावाः कार्यमकुर्वन्। तेन कारणेन एषा भूमिका तु सर्वथा अस्ति। यथा कापि संस्था दृढां भूमिमन्तरा फलं न ददाति। अद्य फलति इत्येतावता पूर्वकृतं तपः न समाप्तं भवति। पूर्वाचार्याणां, पूर्वकुलपतीनां च अन्येषां कर्मयोगिनां यत् यः श्रमविशेषः आसीत् तस्य फलरूपेण अद्य वयम् एतादृशं विशिष्टं स्थानं वयं प्राप्तवन्तः। अद्यत्वे तावत् भारतस्य परिस्थितिः भिन्ना, शैक्षिकसंस्थानां कार्यरीतिः भिन्ना जाता, शैक्षिकसंस्थानेषु व्यवस्था भिन्ना जाता। एतादृश्यां दशायां रीओरियेण्टेशन् आफ् संस्था इत्युच्यते, संस्थायाः पुनर्नवीकरणं तदपेक्षितमासीत्। प्रायशः युगानुकूलरूपेण पुनर्नवीकरणकार्यं मम काले जातमिति अहं चिन्तयामि। कोरोनोत्तरकालः आसीत्, तेन कारणेन परिवर्तनं विश्वे एव सहजमासीत्। तादृशं परिवर्तनयुगं गृहीत्वा यद्यत् कर्म अस्माकं सहोद्योगिभिः स्वीकृतम् आचरितं च, तेन कारणेन यद् नवीकृतं रूपं प्राप्तं तस्य फलमिव A++ श्रेणी अपि प्राप्ता। अतः अहम् आहत्य एषा श्रेणी यत् प्राप्ता, यत् विश्वविद्यालयस्य 50 वर्षाणां परिश्रमस्य कार्यस्य फलमिति अहं चिन्तयामि। पुनर्नवा इति काचित् औषधिः आयुर्वेदे प्रसिद्धा। वयमपि चिन्तयामः अस्माकं विश्वविद्यालयस्य कृते भवतः आगमनं पुनर्नवा इव औषधरूपेण अस्ति इति सर्वेषाम् अस्माकं विचारः। इदानीं वर्षद्वयं सञ्जातं, यदि काश्चन उपलब्धयः अत्र वक्तव्याः तर्हि ताः काः भवितुमर्हन्ति? यथा मया उक्तम् A++ श्रेणी इति अहम् उपलब्धिः इति न कथयामि। एतादृशं विश्वविद्यालयेषु सर्वत्र एतादृशं प्राप्यते। उपलब्धिविशेषं यदि अहं कथयामि, मम दृष्ट्या यत् विश्वविद्यालयस्य, केन्द्रीयसंस्कृतविश्वविद्यालयस्य स्थापनादनु यादृशं स्वरूपं विश्वविद्यालयस्य भवेत्, तत् आनेतुम् एतानि सूत्राणि बहु मुख्यानि आसन्। इदानीं तानि सम्यक् अनुष्ठितानि इति अहं चिन्तयामि। यथा डेमोक्रेसी, विश्वविद्यालयः काचित् स्वायत्तसंस्था भवति। स्वायत्तसंस्थायां तत्र एकरूपेण सर्वेषां समावेशः, सर्वाभिप्रायाणां समावेशः, सर्वेषां सहयोगः अपेक्षितः। निर्णयप्रक्रियायां यदि समुचितस्थाने विद्यमानानां सहयोगः भवति, सहभागिता भवति, सहभागितया विश्वविद्यालये परिवर्तनम् आगच्छति। अतः तद्दृष्ट्या व्यवस्थायाः पुनर्निर्माणम् अपेक्षितमासीत्। तत् अस्मिन् काले रचितमिति मन्ये। केवलं मुख्यालये स्थितस्य कस्यचित् निर्णयेन एतत् कार्यं सम्भवति इति नास्ति, एषः निर्णयः जातः इति न भवेत्। अतः डेमोक्रेसी, डेमोक्रेटिक् स्ट्रक्चर्, डेमोक्रेसी इत्यस्य पुनर्व्यवस्थापनं तत् विश्वविद्यालयस्य विध्यनुगुणं, नियमानुगुणम्, अधिशासनानुगुणं पूर्णतया पालितमिति अहं चिन्तयामि। तेन सह यदि अहं पश्यामि, तत्र डिजिटलैसेशन् कालानुगुण्येन विश्वविद्यालयस्य सर्वासु व्यवस्थासु अङ्कीयव्यवस्था आनीता अस्माभिः। यथा इदानीम् अस्माकं सभाः भवन्तु, अस्माकं कार्यक्रमाणां निरूपणं भवतु, विश्वविद्यालयस्य प्रशासनं भवतु, आर्थिकी व्यवस्था, सर्वत्रापि अस्माभिः डिजिटलैसेशन् इति विषयः आनीतः। तेन कारणेन विकीर्णानां केन्द्राणाम् एकीकरणं सञ्जातं। सहजतया प्रवासमन्तरात् सम्प्रेषणं, कस्यचित् पुरुषस्य प्रेषणेन सम्प्रेषणं न भवति। विषयाणाम् आदानप्रदानम् अतिसहजतया डिजिटल् माध्यमेन भवति। तत्तु विश्वे एव भवति, परन्तु विश्वविद्यालये विशेषः कः इत्युक्ते अस्माभिः तदर्थं व्यवस्था निर्मिता, सर्वे तत्र अन्तर्भाविताः।
तत् डिजिटलैसेशन् द्वितीयः पक्षः विश्वविद्यालयस्य अपेक्षितः आसीत्, तदस्माभिः सम्पादितमस्ति। तृतीयः अंशः डिग्निटि। कस्यचित् विश्वविद्यालयस्य एतादृशस्य प्रतिष्ठितविश्वविद्यालयस्य प्रतिष्ठा यदि समाजे न स्यात्, शैक्षिकसमाजे न स्यात्, यथा इदानीम् अस्मान् परिचिन्वन्ति, न केवलं केन्द्रीयसंस्कृतविश्वविद्यालयः, केन्द्रीयविश्वविद्यालयेषु गणितः इत्येतावन्मात्रेण सर्वेषां परिचयः भवति इति नास्ति। कार्येण, अस्माकम् उपलब्धिभिः, अस्माकं विस्तारेण च। अधुना अहं ससन्तोषं निवेदयितुमिच्छामि, केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्रातिनिध्यं IIM, IIT, NIT इत्यादीनां संस्थानां मध्ये प्रामुख्येन परिगण्यते, प्रातिनिध्यं भवत्येव। तादृशसभासु मया भागः गृहीतः। तत्रत्याः जनाः अस्मान् स्मरन्ति, अस्माकं सहयोगं काङ्क्षन्ते। एतया दृष्ट्या प्रायशः यद् डिग्निटि सम्पादनं यदस्ति तद् विश्वविद्यालयस्य बहु अस्माकं प्रतिष्ठिताः आचार्याः सन्ति, तत्तत्क्षेत्रे परिणताः आचार्याः सन्ति। तेषां विश्वविद्यालयस्य प्रतिष्ठया तेषामपि प्रतिष्ठा भवति, तेषां प्रतिष्ठया विश्वविद्यालयस्य प्रतिष्ठा। एतत् अस्माभिः A++ श्रेणी सम्पादनेन सम्यक् जगति उपस्थापितमिति अहं मन्ये। पूर्वं संस्कृतविश्वविद्यालयाः आधुनिकविश्वविद्यालयानां मुखं प्रेक्षन्ते स्म किमपि तन्त्रं स्वीकर्तुम्। इदानीं सा स्थितिः परिवर्तिता। IIT, IIM प्रभृतीनि संस्थानानि अस्माकं विश्वविद्यालयं प्रति पश्यन्ति, साहाय्यम् अवश्यमेव इच्छन्ति। यथा अस्माकं सामर्थ्यं भिन्नविषयकमस्ति। स्वक्षेत्रे अहं सर्वदा कथयामि, नक्र स्वस्थानमासाद्य गजेन्द्रमपि दर्शति। स्वस्थानम् अस्माकं बहु दृढं भवेत्, स्वस्थाने एव अस्माकं कार्यं बहु सुदृढतरं भवेत्, तदानीं जनाः अवश्यं पश्यन्ति। संस्कृतक्षेत्रे, ज्ञानक्षेत्रे, तन्त्रज्ञानोपयोगेन संस्कृतस्य उपस्थापनपक्षे च वयम् अधुना आधुनिकाः एव सञ्जाताः। तत्र अस्माकं कापि न्यूनता नास्ति। तदर्थं समानतया सर्वे पश्यन्ति, अस्माकं पक्षतः अपि योगदानं ते काङ्क्षन्ति। तृतीयः पक्षः भवता पृष्टः, ओवराल् डेवलप्मेण्ट् विषये, विकासविषये अपि, छात्राणां विकासे केवलम् इन्फ्रास्ट्रक्चर् डेवलप्मेण्ट् इस् नाट् डेवलप्मेण्ट्। चतुर्वृत्तीनां विकासेन विश्वविद्यालयः न विकसति। अत्रत्याः आचार्याः, छात्राः, अत्रत्य कार्यक्रमाः विकसिताः भवेयुः, परिपुष्टाः भवेयुः। अर्थात् 360-डिग्री डेवलप्मेण्ट् इति यदस्ति, सर्वाङ्गीणविकासः इत्यत्र अस्माभिः अवधानं भवेत्। शरीरस्य एकमङ्गं विकसति चेत् विकारी भवति, सर्वाणि अङ्गानि विकसन्ति चेत् स शरीरस्य पुष्टिः इत्युच्यते, शरीरं पूर्णमित्युच्यते। अतः सर्वाङ्गेषु विकासार्थम् अस्माभिः सर्वथा दृष्टिः दत्ता। एतदपि अहम् उपलब्धिं ताम् अहं गणयामि या अस्माकं विश्वविद्यालयकार्यसंस्कृतौ अन्तर्गता। एषा नैसर्गिकी व्यवस्था जाता इति यद्भवति तदेव अहम् उपलब्धिशब्देन कथयामि। एतत् सर्वमपि विश्वविद्यालयस्य सहज दशायां सहजगुणेषु अन्तर्गता इति अहं चिन्तयामि। इत्युक्ते D-चतुष्टयम् इति वयं वक्तुं शक्नुमः समासेन एवं वक्तुं शक्नुमः। महोदय, वर्षद्वये यदा एवम् अस्ति, यदा कश्चित् जनः कस्यचित् विश्वविद्यालयस्य कुलपतिरूपेण स्थानं प्राप्नोति, तदानीं केचन सङ्कल्पाः तस्य मनसि भवन्ति, मया एतत् कर्तव्यमस्ति, एतत् कर्तव्यमस्ति। तादृशः कश्चन सङ्कल्पः यद् भवता कृतः स्यात्, चिन्तितं स्यात्, किन्तु इदानीं यावत् पूर्णतां न प्राप्नोत् इति किमपि अस्ति वा? प्रायशः एकं कार्यं इष्टं परन्तु सङ्कल्पितं न जातम् इति यदस्ति चेत् अस्माकं केषाञ्चित् परिसराणां स्थिरता सम्पादनीया, भूमिः सम्पादनीया, व्यवस्था सम्पादनीया इति स्थितिः वर्तते। यथा मुम्बैनगरे प्रतिष्ठापितः परिसरः अधुनापि स्वस्थानाभावेन स्थिरतां न प्राप्नोति। अतः नाशिकनगरे भूमिः अस्माभिः दृष्टा, व्यवस्थापिता च। अधुना तद्विषये पुरोगतिरस्ति। प्रयागराजक्षेत्रे अपि यत् क्षेत्रं परिसरस्य क्षेत्रमस्ति तदस्मादधीनं नास्ति,
तत् उपवने वर्तते, तस्यापि स्थानान्तरणं स्यात् प्रयासः आरब्धः। देहली मुख्यालये अपि स्थानम् अत्यल्पं, विस्तारः न शक्यः, अतः एतस्यापि मुख्यकेन्द्रस्य विस्तारः भवेत् इत्यपि कश्चन सङ्कल्पः अस्ति। कालः आगतः, वर्षद्वयं जातम्। अस्मिन् वर्षद्वये एष विचारोपि सङ्कल्पितः अस्ति। अस्माकं विश्वविद्यालयस्य वयं सङ्कल्पः, न तु केवलं कस्यचित् व्यक्तिविशेषस्य। सर्वे इच्छन्ति कार्याणि आरब्धानि, परन्तु अवधानं दातुम् अस्माकं समयः नासीत्। वयं मुख्यतः शैक्षिकव्यवस्थासु, आर्थिकसुरक्षासु, विश्वविद्यालयस्य न्याक् इत्यादि कार्यक्रमेषु वयं व्यस्ताः आस्म। अधुना तानि कार्याणि कुत्रचित् स्थिराणि जातानि, पुरोगतिं भजन्ते। अतः एतेषु कार्येषु अस्माकम् अवधानम् अधिकं स्यात् इति मे भाति। महोदय, अन्यः कश्चन प्रश्नः इत्युक्ते प्रायः आक्षेप इव अस्ति। अन्यविश्वविद्यालयस्य जनाः अथवा बाह्याः ये जनाः सन्ति, ये केन्द्रीयसंस्कृतविश्वविद्यालयस्य स्वरूपं न जानन्ति, तेषाम् एवं चिन्तनं भवति, यदा अत्रत्य एतस्य विश्वविद्यालयस्य यः कुलपतिः भवति तस्य कार्यकालः अथवा तस्य जीवनम् अत्यन्तं सरलं भवति इति। यतोहि तेन अत्र मुख्यालये देहल्यां भवितव्यम्, अत्र छात्राः न सन्ति, शिक्षकाः न सन्ति, आन्दोलनानि न भवन्ति। अन्यत्र अन्यविश्वविद्यालयेषु कुलपतयः एतादृशीं स्थितिं न प्राप्नुवन्ति। अतः भवतः कृते एतत् सर्वं सरलम् अस्ति इति ते चिन्तयन्ति। किं वस्तुतः एषा दशा अस्ति, अथवा नहि वन्ध्या विजानाति गुर्वीं प्रसववेदनाम् इति एषा दशा अस्ति? यः पश्यति स पश्यति। वस्तुस्तु कौलपत्यं नाम वेदना इत्यहं न पश्यामि, कष्टमिति अहं न पश्यामि। ये कौलपत्यं मम नूतनं किमपि नास्ति। पूर्वमपि विश्वविद्यालयत्रये मया कौलपत्यं माताकालेन स्वीकृतं। क्वचित् सर्वत्र सङ्घर्षाः नानाविधाः दृष्टाः। कस्यचित् सार्वजनिकविश्वविद्यालयेपि यत्र कापि व्यवस्था नासीत्, दुर्दशा आसीत्, तादृशविश्वविद्यालयेपि वर्षद्वयं मया कार्यं कृतं। तत्रापि सङ्घर्षाः, आन्दोलनानि आसन्, परन्तु मम काले तादृश आन्दोलनानि बहु अत्यल्पानि वा अथवा भवन्ति चेदपि तेषां कश्चन परिहारः दृष्टः। वस्तुतस्तु यत्र छात्राः सन्ति, यत्र अध्यापकबाहुल्यं नास्ति, तत्रैव कष्टं। साक्षात् सम्बन्धः न जायते इत्यतः अस्माकं मनसि अथवा अस्माभिः सङ्कल्पितानि कार्याणि कानि इति वक्तुं साक्षात् विनिमयं कर्तुम् अस्माकम् अवसरो नास्ति। एतदेव कष्टमहम् अनुभवामि। अन्यथा आन्दोलनं किमर्थं भवति, अथवा जनाः किमर्थम् असन्तुष्टाः भवन्ति? तैः यत् कार्यं सङ्कल्पितं तेषां सङ्कल्पाः पूर्णाः न भवन्ति चेत् असन्तुष्टाः भवन्ति। सत्यं। परन्तु तेषां कार्याणि यथा पूर्णानि भवेयुः तत् कार्यं कथञ्चिदपि कर्तुं शक्यते। वयं निरन्तरं सञ्चरामि। पुनश्च वस्तुतः कष्टं नाम छात्राणां साक्षात् सम्बन्धेन व्यवस्थापनं बहु सुलभम्, अन्यद्वारा करणम् इतोपि कष्टं। परन्तु अहं चिन्तयामि, यथा देहल्यां कश्चित् मन्त्री भवति अथवा राजधान्यां कश्चित् मन्त्री भवति, स तु राज्यस्य सर्वेषु भागेषु विद्यमानाभिः प्रजाभिः सह व्यवहरति। एतन्नास्ति सर्वत्र सः भवितुमर्हति इति नास्ति। तथैव एषापि स्थितिः। अतः अहं कथञ्चिदपि न चिन्तयामि यत् दूरात् वयं व्यवहरामः इत्यतः अस्माकं कष्टं नास्ति इति वा। दूरात् व्यवहरामः इत्येव कष्टमिति अहं कथयामि। आन्दोलनानि न भवन्ति इत्यपि न चिन्तयामि। परन्तु आन्दोलनानि न भवन्ति किमर्थम् इत्युक्ते अस्माकं सुव्यवस्था वर्तते चेत्। व्यवस्था समीचीना चेत् आन्दोलनं न भवति। अस्ति चेत् साक्षात् विद्यमानेपि आन्दोलनानि भवन्ति एव। अतः अहं न चिन्तयामि एतत् कारणमिति। अत्र आन्दोलनानि न भवन्ति इति चेत् विश्वविद्यालयस्य संस्कारः, संस्कृतिः भिन्ना न स्यात्। एतदति वैशिष्ट्यं वैशिष्ट्ये विश्वविद्यालये। पूर्वं यः प्रश्नः उपस्थापितः
स तु आधुनिकानाम् आक्षेपः आसीत् प्रायः। इदानीं पारम्परिकाणामपि कश्चन प्रश्नः अस्ति, प्रायः श्रूयते। इदानीं विश्वविद्यालये एषः केन्द्रीयसंस्कृतविश्वविद्यालयः प्रायः न केवलं संस्कृतक्षेत्रे अपि तु सर्वेषु क्षेत्रेषु प्रथमः विश्वविद्यालयः स्यात् कदाचित्, येन नूतनशिक्षानीतेः अल्पीयसि काले क्रियान्वयनं कृतं, पाठ्यक्रमाः परिवर्तिताः, बहवः नवाचाराः भवताम् आगमनेन अत्र विश्वविद्यालये आगताः। शिक्षाक्षेत्रे वा भवतु, शिक्षणे वा भवतु, प्रशासने वा भवतु। इदानीम् अस्माकम् अत्र मुख्यालये ई-आफीस् आरब्धम्, अन्यपरिसरेषु अपि आरम्भः जातः। बहवः नवाचाराः सन्ति, कार्यक्रमाणां बाहुल्यम् अस्ति, आधुनिकतन्त्राणाम् उपयोगः अस्ति। अत्र पारम्परिकाणाम् आचार्याणां काचित् चिन्ता जागर्ति। एतस्य विश्वविद्यालयस्य मुख्यभूतं ध्येयं शास्त्रसंरक्षणं, संस्कृतशास्त्राणाम् अध्ययनम् अध्यापनं। किम् एतैः सर्वैः नवाचारैः शास्त्रसंरक्षणम् इति यद् महत् कार्यं तद् बाधितं न भवति वा? कथं भवति? पश्यतु, तेषाम् आशङ्का अस्ति, तेषां पक्षतः एषः प्रश्नः उपस्थापितः। किम् अत्र समाधानम् इति वयं ज्ञातुम् इच्छामः। मम दृष्टे अहमपि वस्तुतः गुरुकुले अधीतविद्यः, गुरुकुले शास्त्राध्ययनं कृतवान्, अनन्तरमपि पाठितवान्। नैके आचार्याः मत्समानाः अत्र सन्ति, ये निरन्तरं शास्त्राध्ययनं कृतवन्तः, पठन्ति, पाठयन्ति च। किं प्रपञ्चे विमानं चलति ते तावता विमानेन सञ्चरन्ति, नूतनं विमानम् आगतं, विमानसञ्चार्य आगत्य पाठनं क्रियते, किं तस्य शास्त्राध्ययनं नष्टं? सनातनधर्मस्य व्यवस्था वर्तते, तन्त्रज्ञानेन सा व्यवस्था परित्यक्ता जाता। अधुना जनाः ससन्तोषं नानास्तु क्षेत्राणि पश्यन्ति, विमानेषु गच्छन्ति, मोबैल् द्वारा व्यवहरन्ति। किं धर्मः नष्टः? अहं न चिन्तयामि यत् धर्मः प्रगतिविरोधी अस्ति इति, अथवा प्रगतिः, विकासः, प्रपञ्चस्य विकासः, नवाचाराः प्रगतिविरोधिनः अथवा धर्मविरोधिनः, अस्माकं शास्त्रविरोधिनः सन्ति इति नास्ति। यानि संसाधनानि सन्ति, नवाचाराः सन्ति, तेषां विनियोगः कथं करणीयः इति अस्माभिः ज्ञातव्यम्। अतः विनियोक्त्रा यथा तानि संसाधनानि उपयुज्यन्ते तथा अस्माकं शास्त्राणां विकासः। मुख्यं त्यक्त्वा वयम् अमुख्येषु रताश्चेत् एषः प्रश्नः भवति। यन्मुख्यं तत् न त्यक्तव्यम्। अत एव अस्माभिः सर्वथा उच्यते, कथञ्चिदपि नवाचाराः भवन्तु, नवाचाराः शास्त्राध्ययनं परिपोषयन्ति एव, तथा अस्माभिः तेषां विनियोगः कर्तव्यः, व्यवस्थापनम् अस्माभिः लक्षणीयम्। अस्माकं गुरवः सर्वथा नवाचारशीलाः आसन्, परन्तु कदापि शास्त्राध्यापनं न त्यक्तं ते। मुख्यम् आचरणम् अत्यक्त्वा यथा अस्माभिः नूतनवेषाः धीर्यन्ते, नूतनकार्याणि क्रियन्ते, किं श्वासोच्छ्वासं वयं त्यजामः? श्वासोच्छ्वासं त्यक्त्वा कोऽपि किमपि न करोति। तर्हि श्वासोच्छ्वासवत् यदि अहं शास्त्ररक्षणं करोमि तर्हि जीवनं कथं रक्षितं न भवति? नवाचारैः कथं पालितं भवति? श्वासोच्छ्वासैव एतत् सर्वमस्ति इति मया करणीयम्। अतः शास्त्रज्ञाः एवं दृढं मनसि कुर्युः, विश्वविद्यालयेषु आहत्य शास्त्रस्य विकासः कथं भवति इत्युक्ते, अधीतविद्याः, अधीतशास्त्रछात्रः नानाक्षेत्रेषु सञ्चरेत्, नानाक्षेत्रेषु अवसरं प्राप्नुयात्, तत्र शास्त्राणां विनियोगः स्यात्, न तु केवलं शास्त्राणि स्मर्तुं। मम दृढायं विश्वासः, शास्त्राणि विनियोगाय। जीवने यदि शास्त्राणि विनियुक्तानि न भवन्ति, शास्त्रज्ञानं विनियुक्तं न भवति, शास्त्रज्ञानेन प्राप्ता शास्त्रदृष्टिः जीवने उपयोगिनी न भवति, तत् शास्त्रं नश्यतां न। शास्त्रं रक्षणीयमेव, परन्तु कथं रक्षणीयम् इत्युक्ते स्मर्त्वा न रक्षणीयम्। स्मृतिपूर्वकं शास्त्ररक्षणेन प्रयोजनं नास्ति, विनियोगपूर्वकं शास्त्रं रक्षणीयम्। अतः शास्त्रस्य तादृशम् अध्ययनं भवेत्, तस्य दृष्टिः प्राप्नुयात्, तस्य विनियोगः जीवने भवेत्, तावत्पर्यन्तं शास्त्रशिक्षा भवेत्। तदानीं यथा इदानीं नानाशास्त्राणि, अहम् उदाहरणं कथयामि सर्वदा,
लाजिक् इति फिलासफी विभागे पाठ्यते स्म तत्र। सत्यं। तस्य विस्तारः कथं जातः? यदा लाजिक् इति शास्त्रं गणितशास्त्रे प्रविष्टं, विज्ञाने प्रविष्टं, कंप्यूटर् सैन्स् मध्ये प्रविष्टं, नवाचाराः कृताः, लाजिक् इत्यस्य विस्तारः जातः। अतः नवाचारैः संयुक्तं शास्त्रमेव विकसितं भवति इति मम विश्वासः। नवाचारैः शास्त्रबाधा न भवति, शास्त्ररक्षणमेव भवति, विस्तारितं भवति, रक्षितं भवति। अन्यथा एकत्र स्थितं जलं यथा नष्टं भवति, एकत्र स्थापितं पुस्तकेषु स्थापितं केवलं स्मृतौ स्थापितं शास्त्रं नष्टं, सत्यं। विनियुक्तं शास्त्रं रक्षितं भवति। तदर्थं नवाचारः सर्वथा अपेक्षितः। इत्युक्ते प्रवाहः अस्ति अस्माकं शास्त्रेषु, तत् सत्यमेव। विनियोगसन्दर्भे अन्यः अपि कश्चन प्रश्नः अस्ति। एवं संस्कृतक्षेत्रे प्रायः संस्कृतछात्राः वृत्त्यवकाशं शिक्षणक्षेत्रेषु एव प्राप्नुवन्ति। भवन्तः प्रायः कथयन्ति यद् अन्यत्रापि अवकाशाः सन्ति। इदानीं भारतम् अतिरिच्य अन्यदेशेषु संस्कृतछात्रेभ्यः के अवकाशाः भवितुमर्हन्ति, अथवा शिक्षणम् अतिरिच्य अन्यक्षेत्रेषु के अवसराः तेभ्यः भवितुमर्हन्ति इति किञ्चित् यदि मार्गदर्शनं करोति तर्हि छात्राणाम् उपकाराय स्यात्। एषः मुख्यप्रश्नः सर्वथा जनाः अस्मान् सर्वथा पृच्छन्ति, परन्तु अहं न कथयामि कः अवसरः नास्ति संस्कृतक्षेत्रस्य। यदि आङ्ग्लं पठितवतः छात्रस्य सर्वेपि अवसराः सन्ति, सः ब्याङ्क् उद्योगी भवितुमर्हति, शिक्षकः भवितुमर्हति, सः तत्र सिनेमा क्षेत्रे कार्यं कर्तुं शक्नोति, हिन्दी अध्यापकः, हिन्दी पाठकः कश्चित् सर्वेषु क्षेत्रेषु दत्तुं शक्नोति। संस्कृतक्षेत्रेपि तथैव। वृत्त्यर्थं ज्ञानं मुख्यं न, कौशलं मुख्यं। वृत्तिः कुशलाय दीयते, न तु ज्ञानवते न दीयते। एवं शिक्षणवृत्तिरपि शिक्षणे कुशलाय दीयते, केवलं ज्ञानमात्रेण किमपि न प्राप्यते। ज्ञानम् अस्माकं बीजभूतं, कौशलं विनियोगाय, विनियोगसाधनं कौशलं, न तु ज्ञानमात्रं किमपि नास्ति। ज्ञानं सर्वोत्कृष्टं तत्त्वं, परन्तु ज्ञानं वितरितुमपि कौशलमपेक्षितम्। अतः कौशलानि प्राप्य वयं सर्वेषु क्षेत्रेषु वृत्तिं प्राप्तुं शक्नुमः। वस्तुतस्तु कथम् इत्युक्ते, मया लक्षितं कश्चित् छात्रः यदि संस्कृतं पठन् अन्यत् अपि पठति चेत् तस्य व्याल्यू इस् एडेड्। अस्माकं विश्वविद्यालयस्य तद् स्किल् डेवलप्मेण्ट् पुनश्च नियोजनं छात्राणाम्, अस्मिन् विषये भवतः कापि योजना अस्ति वा? मम योजना इत्यपेक्षया अधुना भारतीय व्यवस्थायामेव, शिक्षणव्यवस्थायामेव राष्ट्रीयशिक्षानीतौ एव एषः सङ्कल्पः कृतः। अतः केनापि विश्वविद्यालयेन एतत् कर्तुं न शक्यते इति न भवितुं, संस्कृतविश्वविद्यालयः अपि यतः बहिर्नास्ति। अतः एषः सङ्कल्पः भारत प्रजासङ्कल्पः, अस्माभिः एतत् करणीयमेव। तस्यां योजनायां वयं प्रवृत्ताः। एतदर्थं नूतनव्यवस्था अत्र कल्पिता। वृत्तिशिक्षणार्थमेव, कौशलशिक्षणार्थमेव, वृत्त्यवसराणां परिकल्पनार्थमेव कश्चन प्रकल्पः आरब्धः। डीन् स्टूडेण्ट् वेल्फेर् इत्यस्य अधीने एतत् कार्यम् आरब्धमस्ति। अतः विश्वविद्यालयः अन्ततो गत्वा छात्राणां विकासं पश्येत्। छात्राणां विकासः वृत्तिकल्पनेपि अस्ति, कौशलविधानेपि अस्ति। एतदर्थं बह्व्यः योजनाः आरब्धाः। गतवर्षे अस्माभिः IIT बाम्बे इत्यत्र आन्लैन् द्वारा कौशलशिक्षणार्थं व्यवस्था। सहस्रछात्राः भागं गृहीतवन्तः, शताधिकाः छात्राः तत्र उत्तीर्णतां प्राप्तवन्तः। अर्थात् प्रयासः आरब्धः। सर्वे छात्राः सर्वं कुर्युः इति नास्ति। इदानीं PMKY इति द्वारापि कौशलव्यवस्थापनार्थमपि अस्माभिः सर्वेण केन्द्राणि उद्घाटितानि। विश्वविद्यालयस्य कार्यम् अवसरकल्पनम्। इदानीं धरोहरसंस्थायाः मैनस्क्रिप्टालजि इत्यत्र कार्यं कृतं, मानस्क्रिप्ट् संयोजने कार्यं चलति। तैः सह अस्माकं छात्राः साक्षात्कारे आसन्। अतः क्याम्पस् सेलेक्षन् अपि अस्माभिः आरब्धं। मया भारतीय शिक्षा बोर्ड् इत्यत्रापि मया
निवेदनं कृतम् अस्माकं छात्राणां कृते अवसरः कल्प्यताम् इति। इतः परं क्याम्पस् सेलेक्षन् इत्यत्रापि वयं गच्छामः। अतः चिन्तयामि विश्वविद्यालयस्य यानि कर्तव्यानि तानि क्रियन्ते। अवसराः कथं ग्राह्याः, तेषाम् उपयोगः कथं करणीयः इति छात्राणाम् अध्यापकानां च कार्यं। तत् सहयोगिता सहभागिता च अपेक्षते। विश्वविद्यालयस्य भविष्यदृष्ट्या एकः प्रश्नः इतोपि। सर्वेपि भारतीयाः वयम् एतस्मिन् अमृतकाले 47-अधिक-द्विसहस्रतमे वर्षे अस्माकं देशः विकसितः स्यात्। इदानीं विकसितभारतस्य काचित् कल्पना सर्वेषां हृदयेषु जागर्ति। तस्मिन् समये अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयस्य स्वरूपं कीदृशं भवेत्, किं तत्र भवतः चिन्तनं, ध्येयं किम् अस्ति इति वयं ज्ञातुम् इच्छामः। विकसितं राष्ट्रं नाम समृद्धमेव भवति। समृद्धिः केवलम् अर्थसमृद्ध्या न भवति, अर्थसमृद्धिरपि कश्चन अंशः। उच्यते केषुचिद् राष्ट्रेषु यथा भूतानराष्ट्रे तृप्तिविषये अध्ययनं क्रियते। तत्र जनाः सन्तृप्ताश्चेत् समृद्धिः अस्ति इत्यर्थः। सन्तृप्तिः कथं भवेत्? तदर्थं जनानां संस्कारविशेषः भवेत्, तदर्थं शिक्षा भवेत्, तदर्थं भारतीयशिक्षणं भवेत्। अन्ततो गत्वा विकसितराष्ट्रे एकं भारतीयं रूपम् आनीयते चेदेव विकसितं भवति इति स्पष्टा परिकल्पना। भारतीयशिक्षायां भारतविद्यानां विकासनार्थम् इदानीं यः प्रयासः प्रचलति तत्र केन्द्रीयसंस्कृतविश्वविद्यालयस्य महद्योगदानं भवति। अस्माकमेव पुरोगत्या अग्रेसरत्वे भारतविद्यानां विकासः इति मम दृढो विश्वासः। यतः मूलं यदि दृढं नास्ति तर्हि वृक्षः बहुकालं न जीवति। इत्युक्ते भारतस्य विकासयोजनायां केन्द्रीयसंस्कृतविश्वविद्यालयः केन्द्रीयभूमिकायाम् अस्ति। भविष्यत्येव, अस्त्येव। जनानामपि दृढविश्वासः, निरीक्षा च। यत्र यत्र अहं गच्छामि प्रतीक्षा महती वर्तते। केन्द्रीयविश्वविद्यालयाः, अन्ये IIT संस्थाः च अस्मान् प्रति पश्यन्ति, एते किं यच्छन्ति। दायित्वं वृद्धमस्ति। अतः अस्माकं दायित्वम् अस्माभिः सम्यक् निर्वोढव्यम्। अस्माकमेव अग्रेसरत्वं भवति। विकसितराष्ट्रनिर्माणे महद्योगदानं केन्द्रीयविश्वविद्यालयस्य भवत्येव। अन्ताराष्ट्रीयस्तरेपि विकसितराष्ट्रेषु अन्ताराष्ट्रीयस्तरे विद्यावितरणे महती भूमिका भवति विश्वविद्यालयानां। नानाशास्त्रेभ्यः छात्राः अत्र आयान्ति विद्यामर्जयितुम्। एतस्मात् विश्वविद्यालयेपि विद्यार्जने जनाः अन्ताराष्ट्रीयस्तरे उत्सुकाः भवन्ति। तदपि विश्वविद्यालयस्य दायित्वम् अस्ति। संस्कृतमिति एका भाषा नास्ति, ज्ञानस्य स्रोतः। अतः इदमिदानीम् अस्माभिः सङ्कल्पितं 62 विद्याक्षेत्रेषु डेक्कन् कालेज् इति द्वारा यत् यः विश्वकोशः निर्मितः, विश्वकोशस्य भूमिका निर्मिता, तस्य विस्तारार्थं केन्द्रीयविश्वविद्यालयस्य केन्द्रं तत्र आरभ्यते। तदर्थम् आवयोर्मध्ये तत्र सम्मतिपत्रमपि सञ्जातं। सर्वकारस्य शिक्षामन्त्रालयस्यापि तत्र महान् आग्रहः अस्ति। स्वयं अस्मिन् विषये शिक्षासचिवः तत्र उपस्थितः। चिन्तयामि एतादृशकेन्द्राणाम् आरम्भेन भारतविद्यानाम् IKS इति यदुच्यते अधुना विकासे केन्द्रीयसंस्कृतविश्वविद्यालयस्य महती भूमिका अस्ति। तेन दायित्वेन वयं कार्यं कुर्मः। विश्वविद्यालयस्य अध्यापकानां न केवलं कक्षासु विश्वविद्यालयस्य परिसरमात्रे अपि तु समाजेपि संस्कृतकार्यं विद्यते। समाजे संस्कृतविकासाय संस्कृतविस्ताराय च कार्यं कुर्वाणाः संस्कृतभारतीसदृशाः संस्थाः अपि विद्यन्ते। तेषाञ्च सङ्घटनानां कार्यकर्तॄणाञ्च सहयोगेन समाजे संस्कृतस्य प्रतिष्ठा वर्धिता। तेन विश्वविद्यालयस्य कक्षास्वपि छात्राणां संख्या वर्धिता। अतः मन्ये विश्वविद्यालयः
न केवलं स्वस्य परिसरे अपि तु परिसरात् बहिरपि कार्यं कुर्यात्, तदर्थमपि अस्माकं प्रयासः भवेत्। भवतः यदि अनुमतिः स्यात् तर्हि एकं वैयक्तिकं प्रश्नं प्रष्टुम् इच्छामि। वयं प्रायः सर्वेपि संस्कृतक्षेत्रे ये भवन्तं परिचिन्वन्ति ते जानन्ति, यादृशं महत् दुःखं भवता स्ववैयक्तिकजीवने अनुभूतं। स्वनेत्रयोः पुरतः कुटुम्बजनानां जीवनहानि अपघातेन। एतादृश विषमपरिस्थितौ कथं भवान् आत्मानं पुनः राष्ट्रकार्येषु नियोजितवान्? का तत्र प्रेरणा आसीत्? यतोहि अस्मादृशाः सामान्यजनाः एतादृशेषु अवसरेषु प्रायः नैराश्यसागरे निमज्जिताः एव भवन्ति। सत्यम्, अहं भवता स्मारितः मम जीवने काचित् दुर्घटना घटिता। अहं सोत्साहस्य कार्यं कुर्वाणः आसम्। मम जीवने यदा एषा घटना संवृत्ता तदानीम् अहमपि सामान्य एव। सामान्यः जनः यथा दुःखे निमग्नो भवति तथा अत्यन्तं दुःखितः सन् अहमपि निर्विण्णो जातः, विषण्णो जातः। परन्तु भाग्यचक्राणि एवं भवन्ति। अत एव अहं गुरोः महत्त्वम् इति अहं चिन्तयामि। अस्माकं भारतीयानां श्रद्धा वर्तते, गुरुः उद्धरति। तादृशसन्दर्भे गुरोः अनुग्रहः महान् अपेक्षितः। मम गुरुः अपि तथा अनेके मम गुरवः। अहं स्मरामि, मम गृहमागत्य केचन हस्तं गृहीत्वा माम् अवोचन् किं करणीयमिति उपायान् अवोचन्। वस्तुतः अहं प्रशासनकर्मणि न रतः आसम्। तत्र मम अत्र आचार्यकुटुम्बशास्त्रिणाम् अवगमनम् आगतः। तत् पूर्वं कुलपतयः आसन्। ते माम् अवोचन्, भवान् प्रशासने भवति चेत् भवतः कालः सम्यक् गच्छति, मनः रमते, तत् कार्यं क्रियता इति उपायः तैः सूचितः। अहं कथञ्चित् तदानीं प्रशासनकर्मणि समागतः। तदास्तां नाम मम गुरवः विश्वेशतीर्थश्रीपादाः वाक्यद्वयं मम पुरस्ताद् अवोचन्। एतत् यत् जन्म मानवजन्म प्राप्तमस्ति, एतत् कस्य किञ्चित् साधनाय एतत् दत्तमस्ति, व्यर्थं न करणीयम्। जीवने दुःखं तावत् सहजं, परन्तु तद् उत्तीर्य किमपि करणम्, अन्येषाम् आदर्शरूपेण अन्येषां पुरस्तात् स्थाने तत् कार्यं सर्वे कर्तुं न प्रभवन्ति। अहं भवन्तं सोत्साहं पूर्ववत् सोत्साहं द्रष्टुम् इच्छामि इत्येव वोचन्। सा एव प्रेरणा आसीत्। तदनु मया चिन्तितम्, एतत् भाग्यचक्राणि फलन्ति, अन्यथापि भवति जीवनगतिः, परन्तु एतत् कार्यं मम कृते विधिना निर्दिष्टमस्ति, कार्यं करणीयम् इत्येव सङ्कल्पेन। धन्यवादः महोदय। इदानीं साक्षात्कारस्य अन्यः कश्चन उपक्रमः। अहं कतिपय आशु प्रश्नान् पृच्छामि। कृपया अविचिन्त्य बहुविचारम् अकृत्वा एव झटिति उत्तरं देयम्। मया केचन प्रश्नाः सङ्गृहीताः सन्ति। बाल्यकाले भवतः सम्बोधनं निक्नेम् किम् आसीत्? माता अधुनापि कथयति। श्रीनिवास इत्यस्य दक्षिणदेशेषु सीनु इत्युच्यते। सीनु। ओहो। भवतः प्रियं मित्रं? मित्रद्वयम् अनन्तः गिरिधरश्चेत्। एकस्य नाम वक्तव्यं चेत्? न वदामि। प्रियतमः संस्कृतकविः? कालिदासः। आदर्शः महापुरुषः? मम गुरुः विश्वेशतीर्थः। प्रियतमं पुस्तकं? बदुकलु कलैरि इति रामकृष्णमठस्य जगदात्मानन्दस्य कृतिः। भवतः जीवनस्य मुख्यं लक्ष्यम् एकस्मिन् वाक्ये? शास्त्रसेवा। भवतः इष्टदेवः? कृष्णः। भवतः प्रियः अभिनेता नायकः? अमिताभ बच्चन्। भवतः प्रिया अभिनेत्री? माधुरी दीक्षित्। भवतः प्रियं भोजनं? बिसिबेळेभात्। प्रियतमं स्थानं किम्? भारतम्। भारते किमपि एकं स्थानं वक्तव्यं चेत्? हरिद्वारम्। कुलपतित्वेन प्रियतमा संस्था का? कृपया झटिति वदतु। सर्वाः संस्थाः।
एकस्य नाम वक्तव्यं चेत् कविकुलगुरुकालिदास संस्कृतविश्वविद्यालयः। केन्द्रीयसंस्कृतविश्वविद्यालयेषु सर्वपरिसरेषु प्रियतमः परिसरः कः? सर्वः परिसरः एकस्य नाम वक्तव्यं चेत् न वदामि। प्रिया क्रीडा क्रिकेट्। अवकाशे यदा भवान् किमपि कार्यं न कुर्वन् भवति, किमपि कार्यं नास्ति, तदानीं कथं कालं यापयति? सङ्गीतं। संस्कृतस्य पारम्परिकीं धाराम् इच्छति अथवा आधुनिकीम्? उभयं। वयं यदा कदापि भवतः कृते सन्देशं प्रेषयामः, झटिति उत्तरम् आगच्छति। भवान् शयनं कदा करोति? रात्रौ करोमि, दिवातु न करोमि। जागरणं कदा भवतः? कदाचित् प्रातः अतिशीघ्रं भवति, 3 4 अस्तु महोदय, अस्मिन् साक्षात्कारे अत्र आगत्य अस्माकं बालसुलभानां प्रश्नानां मार्गदर्शनेन समाधानं कृतवान् भवान्। भवतः वर्षद्वयम् अत्यन्तं यशस्विरूपेण अस्माकं विश्वविद्यालये अभवत्। पुनश्च यः कालः अवशिष्यते तस्मिन् अस्माकं सर्वेषामपि विश्वविद्यालये सदस्यानां यानि स्वप्नानि सन्ति तानि सर्वाणि भवतां नेतृत्वे अवश्यं पूरितानि भविष्यन्ति इति वयं सर्वेपि आशास्महे। अस्यां विकासयात्रायां वयं सर्वेपि भवतः अनुयायिनः स्मः। इदानीम् अत्र भवतः बहुमूल्यं समयं वयं स्वीकृतवन्तः। तद् भवान् सुखेन अस्माकं प्रश्नान् उत्तरितवान् इति भवते धन्यवादान् अर्पयामि। सर्वेभ्यः धन्यवादाः। अहमपि भवते धन्यवादम् अर्पयामि। विश्वविद्यालयस्य अस्मिन् उपक्रमे एकः गणः एतादृशं कार्यं करोति, तस्य गणस्यापि धन्यवादं कृतज्ञः अर्पयामि। अस्माकं छात्राः सुदूरेपि विद्यमानाः अस्मासु श्रद्धया विश्वासेन व्यवहरन्ति। अध्यापकाः, कर्मयोगिनः, सर्वेपि आचार्याः विश्वविद्यालयस्य विकासे सर्वथा दृढसङ्कल्पाः। बहुषु सन्दर्भेषु मयि तेषां स्वप्नान् निवेदयन्ति, विश्वासेन निवेदयन्ति, एवं भवेत् एवं भवेत् इति। तानेव सङ्गृह्य अहं कामपि कल्पनां विधाय अत्र अस्माकं विश्वविद्यालयस्य व्यवस्थायां सर्वान् योजयितुं प्रयासं करिष्यामि। एकं तु अहं भवत्सु ससन्तोषं निवेदयामि, सुदृढं निवेदयामि। अत्र भावः शुद्धः अस्ति। शुद्धेन भावेन मम गणेन सह अहं सप्रयासं कार्यं करोमि, सप्रयत्नं कार्यं करोमि। तत्र यत्किं फलं सर्वेषाम् अस्ति, भवतां पुरस्तात् अस्ति, भवन्तः सर्वे प्रमाणम्। धन्यवादः।